जय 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 शम्भो जम्भभिपूर्वदेव प्रणतपदसरोजद्वन्द्वनिर्द्वन्द्वबन्धो जय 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 जन्मस्थेम संहारकार प्रणयसगुणमूर्ते पालयास्मान् प्रपन्नान् वधूमुखम् वैगदपाङ्गरेखम् अखण्डितानन्दकरप्रसादम् विलोकयन् विस्फुरदात्मभावः समे गति श्रीगिरिसार्वभौमः पुरङ्गपाणिः करुणावलोकः सुरोत्तमश्चन्द्रकलावतंसः वधूसहायः सकलेष्टदाता भवच्चसौ श्रीगिरिभाग्यराशिः सन्ध्यारम्भविजृम्भितम् श्रुतिशिरस्थानान्तराधिष्ठितम् सप्रेम भ्रमराभिराममसकृत् सद्वासनाशोभितम् भोगीन्द्राभरणम् समस्तसुमनः पूज्यम् गुणाविष्कृतम् सेवे श्रीगिरिमल्लिकार्जुनमहालिङ्गम् शिवालिङ्गितम् व्यामूलम् सचराचरस्य जगतः पुंसः पुराणी सखी व्यक्तात्मा परिपालनाय जगतामाप्तावतारावलिः दुष्टध्वंस सदिष्टदानविधये नानासनाध्यासिनी श्रीशैलाग्रनिवासिनी भवतु मे श्रेयस्करी भ्रामरी यत्तेजः परमाणुरेतदखिलम् नानास्फुरन्नामभिः भूतम् भावि भवच्चराचर जगद्धत्ते बहिश्चान्तरे सा साक्षात्